जय भीम नमो बुद्धाय आपल्यासाठीच आम्ही बुद्धवंदना धम्मवंदना संघवंदना त्याचबरोबर बुद्ध, बुद्ध आणि त्यांचा धम्म वर्षावासाच्या काळात सर्वांनी श्रवण करावा म्हणून आपल्यासाठी मंगल मैत्रीपूर्वक यूट्यूब चॅनलला टाकत आहोत यूट्यूबचे नाव आहे महापुरुषांची विचारधारा नक्की ऐका आणि चॅनलला सबस्क्राईब करायला विसरू नका शेअर करा धन्यवाद अर्हं सम्मासंबुद्धो बुद्धं भगवा भगवन्तं अभिवादेमि स्वाखातो भगवता धम्मो धम्मं नमस्सामि सुपटिपन्नो भगवतो सावकसङ्घो सङ्घं नमामि नमो तस् भगवतो अरहतो नमो तस् भगवतो अर्हतु संबुद्धस्स तस् भगवतो अरहतो सं मासम्बुद्धः बुद्धं शरणं गच्छामि धम्मं शरणं गच्छामि सङ्घं शरणं गच्छामि द्वितीयं पिबुद्धन् शरणं गच्छामि द्वितीयं पिधमं शरणं गच्छामि द्वितीयं पि शरणं गच्छामि तदीयं पिबुद्धं शरणं गच्छामि ततियंपि धम्मं धमं शरणं गच्छामि तदीयं पि सङ्घं शरणं गच्छामि पाणातिपाता वीरमणि सिक्खापदं समादियामि अधिम्नदाना वीरमणि सिक्खापदं समादियामि कामे सुमिच्छाचारा वीरमणिक् सिक्खापदं समादिमि मूसावादा वेरमणि सिक्खापदं समादिमि सुरामेरयमज पमादठाना वीरमणि सिक्खापदं समादियामि गन्धगुणपेतं एतं कुसुमसन्तति पूजयामि मुनिन्दस्सीपादसरोरुहे पूजेमि बुद्धकुसुमेन पूयेन मेतेन च भूतु लभामि मोक्षं पुं मिलायाति यथा इदं मे कायो तथा याति विनाशभावम् गन्धसम्भारयुतेन धूपेनाः सुगन्धिना पूजये पूजनेये तं पूजभाजनमुत्तमं सुगन्धिकायवदन अनन्तगुणगन्धिना सुगन्धिनाः गन्धेन पूजयामि तथा गतं घनसारपदीतेन दीपेन तमधंसिना तिलोकदीपं सम्बुद्धं पूजयामि तमोनुदं बुद्धं धम्म च सङ्घ च सुगततनुभावा धातु धातुगभे लङ्काय जम्बुदीपे तिदसपुरवरे नागलोके च धूपे सभ्ये बुद्धं स बिम्बे सकलदशदिशे केशलोमादिधातुवन्दे सभ्ये विबुद्धः सदर्बलतनुज बोधिचेतियं नमामि वन्दामि चेतियं, चेतियं सभ्यसभ्यठाणेषु पतिदित्तं बुद्धरूपं सकलं सदा यस्य मूले निशिनो अका। पतो सब्बयुतं सत्था वन्दे तं बोधिपादपम् इे ते महाबोधिलोकनाते पूजिता अहम पीते नमस्मी बोधिराजा नमोस्तु ते नमोस्तुते नमोस्त बोधिराज नमोस्तु इति सो भगवा अर्हंसंवासंबुद्धो विद्याचरणसम्पन्नो सुगतो लोकविदु अनुत्तरो पुरुषदम्मसारथी सत्था देवमनुस्सानबुद्धो भगवाति दे। ये च बुद्धातिता च ये च बुद्धा अनागता पचपन्नात् ये बुद्धा अहं वन्दामि सर्वदा नद्धि मे आयं बुद्धो मे शरणं वरं एतेन सच्चवच्चेन होतु मे जयमङ्गलम् उत्तमङ्गेन वन्देहपादपंशुवरुत्तमं बुद्धेयो खलितो दोषो बुद्धो तं ममं यं किञ्चिरतनलोके विजति विविधापुथु रतनं बुद्धसमं नद्धि तस्मात् सोऽी भवन्तु मे योऽसन्निसिंहो वरबोधिमूले मारं ससेणं महन्ति विजत्वा। सम्बोधिमगच्छि अनन्तयानो लोकुत्तमो तं प्रणमामि बुद्धं स्वाख्यातो भगवता धम्मो संदिठिको अकालिको एहि पसिको ओपने ओपनेको पचतं वेदि तबो वियुहिति धम्मं जीवित पर्यंतं शरणं गच्छामि ये च धम्मा तीता च ये च धम्मा अनागता पचुपन्ना ये धम्मा अहवंदा सब्बदा नथि मे शरणं अय्यं धंमो मे शरणं वरं एतेन सज्जवच्चेन होतु मे जयमङ्गलम् उत्तमङ्गेण वन्देह धम्म च द्विविध वरं धं यो खलितो दोषो धम्मो खमतुं तं मम यं किञ्चिरतनं लोके विज्यति विविधापुथु रतनं तस्मा तस्माशोद्धि भवन्तु मे आर्यपथो जडानं मोखप्रवेशाय उजुको धम्मो अयं सन्ति करोपणीन्तो नियानिको तं प्रणमामि धम्मम् सुपटिपन्नो भगवतो सावक सङ्घो भुजुपटिपन्नो भगवतो सावक आयपटिपन्नो भगवतो सावक सामिचिपटिपन्नो भगवतो सावक सङ्घो यदिदं चतारि पुरुषयुगानि अट्टपुरुषपुग्गला एष भगवतो सावक आहुनेयो पाहुनेयो दक्षिणेयो अञ्जलीकरणीयो अनुत्तरं पुय्यखेतं लोकसाति सङ्घं जीवितपर्यन्तं शरणं गच्छामि ये च सङ्घादिता च ये च सङ्घा अनागता पशुपन्ना च ये सङ्घा अहं वन्दामि सर्वदा नथि मे शरणं अय्यम् सङ्घो मे शरणं वरं एतेन सच्चवज्जेन होतु मे जयमङ्गलम् उत्तमङ्गेन वन्देह सङ्घश्च तिविधूतमं सङ्घेयो खलितो दोषो सङ्गो तं ममं यं किञ्चिरतनं लोके विज्यति विविधापुथु रतनं सङ्घसमं नद्धि तस्मा सोऽ भवन्तु मे सङ्घो विशुद्धो वरदक्षिणेयो सन्तीन्द्रियो शब्दमल्पहीनो गुणैः नैकैः समृद्धिपतो अनाशभो तं प्रणमामि सङ्घम् सहस्रमभिनिमित्तसायुधन्तं गिरिमे खलम् उदित घोरससेन मारं जित्वा मुनिन्दो तं ते जसा भवतु ते जयमङ्गलानि घोरं पनालभक्कमखमदथयखन्तिसुदन्तविधिना जित्वा मुनिन्दो तं तेजसा जसा भवतु ते जय मङ्गलानि नालागिरिङ्गजबरङ्गतिमत्तभूतं दावग्िचक्रमसनीवसुदारुणन्तम् मित्तम्बुसेकविधिनाजितवामुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि उःखितखग्गमतिहत्तसुदारुणन्तं धावन्ति योजनपथङ्गूलिमालवन्तम् विधिभिक्सङ्खतमणुजित वा मुनिन्दो तेजसा भवतु ते जय मङ्गलानि गत्वा न कट्ठमुदरङ्गिव गग्नीया चिच्चाय दुट्ठवचनञ्जनकायमज्जे सन्तेन सोमविधिना जितवा मुनिन्दो तं तेजसा भवतु ते जय मङ्गलानि विहाय सच्चं विहायमतिसच्चकवादकेतुं वादाभिरोपितमणङ् अन्धभूतं पय्यापदीपजलितो जित्वा मुनिन्दो तं तेजसा भवतु ते जय नन्दोपनन्दभुजङ्गनिबुधं महिन्दी पुत्रेन थेरभुजगेन दमापयन्तो इदुपदेशविधिना जित्वा मुनिन्दो दं ते भवतु ते जय मङ्गलानि दुग्गाहदिभुजगेन सुदट्ठहत्थम् था ब्रह्मं विशुधिं युतिमिद्दिवकाभिधानं यानागदेन विधिना जित्वा मुनिन्दो तं ते जसा भवतु ते जयमङ्गलानि हीतापि बुद्धजयमङ्गलगाथा यो वाचको दीनदिने सर्ते मतन्दी हित्वाननेकविधानि चूपद्वानि मोखं सुखम् अधिगमेय नरो सपयो साधु साधु साधु, साधु. सिद्धिया सब रोग विनाशाय भवे दुख विनाशाय भवे निर्वाणसन्धिके वन्ते अनुंगहं कत्वा परितं घृतमङ्गलं समन्ताचक्रवालेषु अयागच्छन्तु देवता सद्धम्म मुनिराजः सृणन्तु सग्गमोखदं धं सवणकालोऽयं भदन्तः धंम सवणकालोऽयं भदन्त धंम सवणकालोऽयं भदन्ता ये सन्ता सन्तचित्ता ते शरणशरणा सरन एथन् लोकान्तरे वा भूम्मा भुम्मा च देवा गुणगणगहना व्याभटा सभकालं एते आयन्तु देवा वर्कणकमये मेरुराजा वसन्तो सन्तो सन्तो सहन्तु मुनिवर वचणां सो तु मग्ग समग्ग सप्ते सूचक वाले सू यखा देवाच ब्रह्माणु यं अम्भे कंथं कंतंग तुयंग सब सम्पत्ति साधकं सभे तं अरमोदित्वा समग्गा शासने ग्रता प्रमादरहिता होन्तु अरखासु विशेषतं शासनस्स सलोके सबुद्धि भवतु सब्बदा शासनपि देवा लोकश्च देवारखन्तु संधि सन्धिहन्तु सुखी सव्ये परिवारे हि अन्तणो अनिधा सुमनाहोतु सह सव्यैः राज राजतो वा चोरतो वा मनुष्यतो वा अमनुष्यतो वा अद्यतो वा उदगतो वा पिशाचतो वा घानुगतो वा कण्ठकत्व वा नखततो वा जनपदरोगतो वा असद्धमत्तो वा असन्दिथतो वा असप्पुरिषतो वा चण्डहत्ति असमीगोणकुक्कुर अहिवीक्षिकामणि सप्पदीप् अच्छतरच्छ सुकरमहिष यः रक्खसादिः नानाभयतो वा नानारोगतो वा नाना वा गहन्तु यस्सानुभावतो यःखानेव दस्यन्ति भीषणं यहि रतिदिव मतन्दितो सुखं सुपतिसुत्ते च पापकिञ्चि न पश्यति एवमादिगुणुपेतं परितं तं भडामहे करणीयमद्धकुशलेन यङ्क्तं सन्तं पदं अभिसमेच्छ सकोजु च सुजुच सुवचोचस्समुदु अणतिमाणि सुभरोच शुभरोच सल्लहू सल्लूकवुत्ती संतिंद्रियोच नीपकोच अप्पगो गिद्धो नच खुदं समाचरे किंची येन वियुपरे उपदेयु सुखिनो वा खेमिनो हुन्तु सब्बे सत्ता भवंतु सुखी तत्ता येचिपानूत वा थावरा वा अनवशेषा दीर्घा वा ये महन्ता वा मजिमारस्य अणुकथूला दिट्ठा अदिट्ठा ये च दूरे वसन्ति अविदूरे भूता वा सम्भवेसि वा सभ्ये सन्ता भवन्तु सुखी तत्ता न परोपरं निकुभेत्थ नातिमयेत्थ कथचिन किञ्चित् व्यारोसनापटिघसय्य नायमय्यस्य दुःखमिच्छेय माता यथा नियं आयुसा आयुषा एकपुत्रमनुरख्ये एवमपि सभभूतेषु मानसं भावये अपरिमाणं मेतं सभलोकास्मि मानसं भावये अपरिमाणं अधोच तिर्यच्च असंवादं अवेरं असपतं तिट्ठं चरणनिषिण्णो वा शयानो वा यावत स विगतमिद्धौ एतं सतिं अधिठेय ब्रह्ममेतं विहारं विधङ्माहु धिट्ठच्च अनुपगमशीलवा दर्शनेन सम्पन्नो कामेषु विनेयगेधं न हि जातु गभसेयं पुनरेतिति। दुःखपत्ता च निःखा भयपत्ता च निभया सुखपत्ता च निशोखा हन्तु सभ्येऽपि पाणिनो एतावता च अम्मेहि सभतं तुय्यसम्पदं सभ्यदेवानुमोदन्तु सभ्यसम्पत्ति सिद्धिया दानं ददन्तु श्रद्धाय शीलं रखन्तु सपदा भावना भीरता सब्बे बुद्धा बलपत्ता पच्च का यंग बल अर्णच तेजे नक्ख बंधा सभ्यसु आकासट्ठा चूमठ्ठा देवा नागा नगा महेंद्रिका पूयंता अनुमोद्वा चिंग शासनं बुद्धसाषण आकाश्ठा चुमठ्ठा देवा नागा महेंद्रिका पूयंता अनमोद्वा चि रखु धम्मदेश

इमाय धम्मानुधम्म पटिपत्यय बुद्धं पुजेमि इमाय धम्मानुधम्म पटिपत्यय धम्मं पुजेमि इमाय धम्मानुधम्म पटिपत्य सङ्घं पूजेमि अद्धा इमाय पटिपत्य जातिजरामरणं महापरिमुच्चसामि इमिना पूयं बालसमागमो सतं समागमो होतु यावनिबाणपत्ति या देवो वसत्तु कालेन सस्य सम्पत्तिहेतु च भीतो भवतु लोको च राजा भवतु धम्मिको सद्वितीयो विभजन्तु सवरो गो विनसतु माते भवन्तरायो सुखी दिघायुको भव भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वबुद्धानुभावेन सदा सोन्थी भवन्तु ते भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वधर्मानुभावेन सदा सोन्थी भवन्तु ते भवतु सर्वं मङ्गलं रक्षन्तु सर्वदेवता सभ्यसङ्घानुभावेन सदा सोऽी भवन्तु ते